ॐ श्री त्रिपुरसुन्दर्यै नमः। Saundaryalahari shloka 65-66। रणे जित्वा दैत्यानपहृत शिरस्त्रैकवचिभिः निवृत्तैश्चण्डांश त्रिपुरहरनिर्माल्य विमुखैः विशाखेन्द्रोपेन्द्रैः शशिविशदकर्पूरशकलां विलीयन्ते मातस्तव वदनताम्बूलकबलाः। विपञ्च्या गायन्तीं विविधमपदानं पशुपतेः त्वयारब्धे वक्तुं चलितशिरसा साधुवचने। तदीयैर्माधुर्यैरपलपिततन्त्रीकलरवां निजां वीणां वाणी निचुलयति चोलेन निभृतम्।